श्रीगुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। धर्मगुब्धर्मकृद्धर्मी धर्मकृद्धर्मकृद्धर्मी धर्मगुब्धर्मकृद्धर्मी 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 सदसक्षरमक्षरम् सदसत्क्षरमक्षरम् सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर् अविज्ञाता सहस्रांशुर् अविज्ञाता सहस्रांशुर् विधाता कृतलक्षणः विधाता कृतलक्षणः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थस् गभस्तिनेमिः सत्त्वस्थस् गभस्तिनेमिः सत्त्वस्थस् सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः आदिदेवो महादेवो आदिदेवो महादेवो आदिदेवो महादेवो देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः गम्यः का गुण गम्यः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता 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 कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमः सोमपोऽमृतपः सोमः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः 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 विनयो जयः सत्यसन्धो विनयो जयः सत्यसन्धो विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी जीवो विनयिता साक्षी जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः मुकुन्दो मितविक्रमः मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा अंभो కూడా వస్తుంది अंभो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः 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 अजो महार्घः स्वाभाव्यो अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः मित्रः काकुंडा मित्रः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः ప్రమోదనలో ఒత్తు లేదు जितामित्रः प्रमोदनः आनंदो नंदनो नंदस् आनंदो नंदनो नंदस् आनंदो नंदनो नंदस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो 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 महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् महाशृङ्ग मेरी महाशृङ्गः श्रुतान्तकृतो महाशृङ्गः कृतान्तकृतो महाशृङ्गः कृतान्तकृतो महाशृङ्ग అంటే మీకు షా కింద కొట్టసుడి అన్నట్టు వస్తుంది महाशृङ्गः कृतान्तकृतो महाशृङ्गः कृतान्तकृतो महावराहो गोविन्दस्
महावराहो गोविन्दस् महावराहो गोविन्दस् सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः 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 वेधास्वाङ्गोजितः कृष्णो वेधास्वाङ्गोजितः कृष्णो वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः भगवान् भगहानन्दी भगवान् भगहानन्दी भगवान् भगहानन्दी वनमाली हलायुधः वनमाली हलायुधः वनमाली वनमाली हलायुधः वनमाली हलायुधः आदित्यो ज्योतिरादित्यस् आदित्यो ज्योतिरादित्यस् आदित्यो ज्योतिरादित्यस् सहिष्णुर्गतिसत्तमः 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 మళ్ళా శ్లోకం మొత్తం కలిపి చెప్పుకుందాం. धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः आदिदेवो महादेवो देवेशो देवभृद्गुरुः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतः सोमः पुरुजित्पुरुषत्तमः सोमपोऽमृतपः सोमः पुरजित्पुरुषत्तमः ఇక్కడ సోమపో మృ అని ఒత్తకూడదు. మృ అంటే మృతప అయిపోతుంది. అమృత అసలు యాక్చువల్గా మనం మొత్తం కలిపి చెప్పేటప్పుడు అమృత అనే వినపడాలి కానీ మృత అని వినపడకూడదు. सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः सोमपोऽमृतपः सोमः सोमपोऽमृतपः सोमः पुरजित्पुरुषत्तमः पुरुजित्पुरुषत्तमः सोमः पुरुजित्पुरुषत्तमः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दास्यार्हः सात्वतां पतिः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिसयोऽन्तकः अम्भोनिधिरनन्तात्मा महोदधिसयोऽन्तकः अम्भोनिधिरनन्तात्मा
शान्तात्मा मोहोदधिशयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सच्च धर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सच्च धर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सच्च धर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी महावराहो गोविन्दः सुषेणः कनकाङ्गदी महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः भगवान् भगः नन्दी वनमाली हलायुधः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः हरिः ओम्।